श्रीशिवमहिम्नस्तोत्रं श्रीगणेशाय नमः। गजाननं भूतगणादिसेवितं कपीथजम्बोफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। श्रीपुष्पदन्त उवाच। महिम्नः परं ते परमविदुषो याद्यसदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथवाच सर्वस्वमतिपरिणामावधिगृह्णन् ममापेश स्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयो रतद्व्यावृत्त्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतस्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवत पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता। तवैश्वर्यं यात्ता जगदुदयरक्षाप्रलयकृत् त्रयी वस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् मरदरमणीयामरमणिं विहन्तुं व्याक्रोशीं विदधत इहैके जडधिया। किमिह किं कायः खलु किमुपायस्त्रिभुवनं किमाधारोधत सृजति किमुपादान इति च। अतैर्कैश्वर्यै त्वय्यनवसरदुःस्थो हतधिया कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगतः। अजन्मनो लोकः किमवयवन्तोऽपि जगता मधिष्ठतरं किं भवविधिरणादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दस्त्वां प्रत्यमरवरसंशेरत इमे। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्यादृजुकुटिलनानापथजुषां ऋणिनामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीया तव वरदतन्त्रोपकरणं। सुरस्तां तां वृद्धिं दधति तु भवद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वा ध्रुवमिदं परो ध्रव्याध्रव्ये जगति गदति व्यस्तविषये। समस्तेऽपि तस्मिन् पुरमथनतैर्विस्मित इव। स्तुवञ्जिह्रेमि त्वां न खलु ननु धृष्टमुखरता। तवैश्वर्यं यत्नाद्यदुपरि विरञ्चिर्हरिरधः परिच्छेत्तुं यतवनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धावरगुरुगृणाभ्यां गिरिशयत् स्वयं तस्थिताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादपाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहूनभृतरणकण्डोपरवशान् शिरः पद्मश्रीनिरचितचरणाम्भोरुहबली स्थिरायस्त्वद्भक्तिस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्यात्वात् सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खल यदृद्धिं सूत्रां नो वरद परमोच्चैरपि सती मधश्चक्रीबाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरीत्वा चरणयोर्न कस्याप्योन्नत्यै भवति शिरसस्त्वय्यवनतिः। अखण्ड ब्रह्माण्डक्षयचकितदेवासुरकृपां विधीयस्यासीद्यस्त्रिनयनविशां संहृतवतः सकल्माषः कण्ठे तव न कुरुते नाश्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखा सपश्यानिशत्वमितरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि वशिषुपाथ्यः परिभवः महीपादाघाताद् व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्याद्भुजपरिघरुग्नग्रहगणं मुहुर्द्योर्द्योस्थ्यं यात्यनिभृतजटाताडिततटा जगद्रक्षयै त्वं नटसि ननु वामैव विभुता वियद्व्यापितारगणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलघुदृष्टशिरसि ते जगद्विपाकारं जलधिवलयं तेन कृतमित्यनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिशर इति दिधाक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयैः क्रीडन्त्यो न खलु परतन्त्रः प्रबुधिया हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेको नेतस्मिन्निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतो सुप्ते जाग्रत्वमसि फलयोगी क्रतुमतां। स्वकर्म प्रध्वस्तं फलति पुरुषाराधनमृते। अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतो श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः। क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृता ऋषीणामार्त्विज्यं शरणदसदशः सुरगणः। क्रतुभ्रंशस्त्वत्तः क्रतुफलविधानं व्यसनिनो ध्रुवं कर्तुश्रद्धा विधुरमभिचाराय हिमखः। प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहिद्भूतामृरमयिषु मृषस्य वपुषा। धनुष्पाणिर्यातं दिवमपि सपत्राकृतममुं प्रसन्तं तेद्यापि त्यजति न मृगव्याधरभस। स्वलावण्यशंसाधृतधनुषमंहाय तृणवत् पुरप्लोष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि। यदि स्त्रैणं देवीयमनिरतदेहार्धघटनां दवैति त्वां मद्धावत वरदमुग्धा युवतयः। श्मशानेष्वा क्रीडा स्मरहरपिशाचः सहचरास्थिता भस्मालेपः स्रगपिर्निकरोटिपरिकर। अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मार्तॄणां वरद परमं मङ्गलमसि। मनः प्रत्यक्चित्ते सविधमवधायात्तमरुतः प्रहिषद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः। यदालोक्याह्लादं हृदयिव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनास्तात्किल भवान्। त्वमार्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहस्त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च। परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्त्वं वयमिह तु यत्त्वं न भवसि। त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरा नकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्णविकृति। तुरीयं ते धाम ध्वनिभिरवरुन्धनमनुभिः समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदं। भवः शर्वो रुद्रः पशुपतिरथोग्रसः महास्तथा भीमेशानाविति यदभिधानाष्टकमिदम्। अमुष्मिन् प्रत्येकं प्रविचरति देवाश्रुतिरपि प्रियायस्मै धाम्नि प्रणिहितनमस्योऽस्मि भवते। नमो निदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः। नमो वार्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः। वपुष्पादुर्भावादनुमितमिदं जन्मनि पुरा पुरारेणा क्वापि क्षणमपि भवन्तं प्रणतवान्। न मन्मुक्तः सम्प्रत्यहमतनुरग्रे प्रणतिमान् इति क्षन्तव्यं तदिदमपराधद्वयमपि। बहलरजसे विश्वोत्पत्तौ भवाय नमो नमः। प्रबलतमसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणतिचेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिने शश्वरुद्धिः इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम्। असितगिरिसमं कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनीपत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं नयाति। असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुरुत्तैस्तोत्रमेतच्चकार। अहरहर्णवद्यं दुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्थतात्र प्रचुरतरधनायो पुत्रवान् कीर्तिमांश्च। दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीम्। असमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी शिवमीश्वरवर्णनं। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम्। कुसुमदशननामा सर्वगन्धर्वराजा शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीद्दिव्यदिव्यं महिम्नः। सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानस्तवनमिदममोघं पुष्पदन्तप्रणीतं। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महिषः। इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। ॐ महादेव शिव शङ्कर शम्भो उमाकान्त हर त्रिपुरारे। मृत्युञ्जय वृषभध्वजशूलिन गङ्गाधर मृडमदनारे। हर शिव शङ्कर गौरीशं वन्दे गङ्गाधरमीशं। शिवरुद्रं पशुपतिमीशानं कलये काशीपुरीनाथं। ॐ जय शम्भो। शम्भो शिव गौरी शङ्कर जय शम्भो। ॐ महादेव शिव शङ्कर शम्भो उमाकान्त हर त्रिपुरारे मृत्युञ्जय वृषभध्वज शूलिन गङ्गाधर मृडमदनारे हर शिव शङ्कर गौरीशं वन्दे गङ्गाधरमीशं शिवरुद्रं पशुपतिमीशानं कलये काशीपुरीनाथं। ॐ जय शम्भो जय शम्भो शिव गौरी शङ्कर जय शम्भो। ॐ महादेव शिव शङ्कर शम्भो उमाकान्त हर त्रिपुरारे मृत्युञ्जय वृषभध्वज शूलिन गङ्गाधर मृडमदनारे हर शिव शङ्कर गौरीशं वन्दे गङ्गाधरमीशं शिवरुद्रं पशुपतिमीशानं कलये काशीपुरीनाथं। ॐ जय शम्भो शिव गौरी शङ्कर जय शम्भो। ॐ जय शम्भो शिव गौरी शङ्कर जय शम्भो। ॐ शिव शिवेति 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 वा हर हरेति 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 वा भव भवेति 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 वा मृड मृडेति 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 वा भज मनः शिवमेव निरन्तरं जप मनः शिवमेव निरन्तरं स्मर मनः शिवमेव निरन्तरं रट मनः शिवमेव निरन्तरम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमः पार्वतीपतये हर हर महादेव। अवधूतचिंतन श्री सद्गुरुदेव दत्त दत्त श्री स्वामी विजय चैतन्य महाराज की जय। गेले। दबाव त्याला बटन बटन हे बटन खाली मग.